अनिलमथा नयेद् वामया च मध्यगया। मध्य गया सुषुम्ना नाड्य त्रिविधः भवति प्राणायामः रेचक पूरक कुंभक भेदा विविधा प्रभंजनायामः मुंचेद दक्षिणया अनिलमथा आनयेद वामया च मध्यगया। मध्यगया अर्थात नाड्या वामनाड्या आनयेत् पूरकं कुर्यात् तदनन्तरं कुंभकं तदनन्तरं दक्षिणाड्या रीचयेत् एवं विपरीतेन दक्षिणाड्या पूरकं तदनन्तरं कुंभकं तदनन्तरं वामनाड्या रेचकम् योत् प्राणायाम अत्र पदोपादाचार्यवर्येण किं लिखितं योग प्रयोजनमाह यैरिति उर्वोपरि विन्यस्य सम्यक् पादतले उभे अत्र पञ्च एव मुख्यानि आसनानि भवन्ति। पद्मासनं पूर्वोपरि सम्यक् पादतले उभे अंगुष्ठौ जनपदिनीयात् हस्ताभ्यां व्युत्क्रमेण एवं हस्तौ पृष्ठतः कृत्वा दक्षपादेन दक्षहस्तेन वामगुल्प वाम वामप्रपदं वामहस्तेन दक्षप्रपदं गृहीत्वा भवति पदमासनं बद्धपदमासनं। एवं जानोर्वरोरन्तरासम्य अन्तरे अन्तराले उभे पादतले कृत्वा ऋजुकायुः विषेत् एतत् स्वस्तिकासनं विदुः। सीवन्याः पार्श्वयोर्न्यस्येत् गुल्फयुग्मं सुनिश्चितं वृषणादः पार्श्वपादौ पाणिभ्यां परिवत्सहेत इति भद्रासनम्। पूर्वोः पादौ क्रमान्यसे जानवोः प्रत्यङ्मुखाङ्गुलिः करौ निदध्यादाख्यातं वज्रासनम् उत्तमम्। एवं वज्रासनं भद्रासनम् अत्र यत्रोक्तं सीवन्याः वामयोः वामपार्श्वयोः गुल्फयुग्मं सुन्यसेत तद्भवति भद्रासनम्। संस्थापये च नाड्येत् एवं उक्तानि रेचकादीनि षोडश द्विगुणे चतुष्षष्टिमात्रकानि तानि च क्रमशः। तो पूरकरेचककुम्भयोः मात्रा कति स्यात् षोडशमात्रा परिमितं पूरकं तद्विगुणितं द्वात्रिंशत् मात्रा परिमितं कुंभकं कुंभकं और तच्चतुर्गुणितम् अर्थात् चतुष्षष्टिमात्रा मात्रकं भवति रेचकम्। एवं विपरीतक्रमेण अत्र एवम् एव अवधेयं यत् येन नासा रन्ध्रेण पूरकं भवति रेचकं भवति तेनैव पूरकं भवति और येन पूरकं भवति पुरा तेन रेचकम् आरभ्य पूरकं कुंभकं पूरकं रेचकं कुंभकम् इति भवति एकः प्राणायामः। एवं प्राणायाम आसनं पंचविधम आसनम और पंचविधम प्राणायामम प्रणवोपास्तौ यत्र प्रणवोपासना क्रियते तत्र मुख्यं किं ततः प्रत्यक्षचेतनाधिगमः प्रत्यक्षचैतन्यस्य अधिगमः भवति आसनेन ये प्रणवेन तज्जपस्तदर्थभावनम् अर्थभावनया प्रणवस्य भवति जपः सज्जवस्तदर्थभावना ततः प्रत्यक्षचेतनाधिगमः। तो यत्र प्रत्यक्षचेतनाधिगमः एव मुख्यं तत्र अन्येषाम् आसनानां गौणम् अन्येषाम् आसनानां तत्र मुख्यत्वं न भवति। अत एव पञ्च एव आसनानि और प्राणायामः अपि त्रिप्रकाराः एव प्राणायामः। चित्तात् मैक्यधतस्य प्राणस्य स्यात् संगृतिः स्थानात् प्रत्याहारो ज्ञेयश्चैतन्ययुतस्य सम्यक् अनिलस्य चित्तात्मैक्यचित्ते चित्तस्य प्राणेन ऐक्यं यदानीं धार्यते तो संहृति स्थानात् येभ्यः स्थानेभ्यः यत्र ततः संहरणं ततः व्यावृत्य आकृष्य वृत्तीन् आकृष्य चित्ते पुनः पौन्येन बारंबारं निवेशनं भवति प्रत्याहारः।
चैतन्ययुतस्य सम्यक् अनिलस्य तत् प्राणायाम और प्रत्याहार इत्यनयोः कश्चित् एतत्र दृष्टान्तम् उपनिषदः न गतेन यत्र प्राणबन्धनं हि सौम्य मनः अत्र मनचित्तपर्याय यथास्तु पुनीः सूत्रेण प्रवक्ताः दिशं दिशं पतित्वा अन्यत्रायतनम् लब्ध्वा स्वबन्धनमेव उपाश्रयते एवमेव प्राणबन्धनं सौम्य मनः तो चित्तं विषयेषु धावमानं ततः चित्तवृत्ति न आकृष्य प्राणे प्राणसूत्रे विश्रान्तिं प्राप्नोति तस्य नाम भवति प्रत्याहारः स्थानस्थापक कर्म प्रोक्ता स्यात् धारणे इति तत्त्वज्ञैः तो स्थान स्थापक स्वस्व गोलकेभ्यः इन्द्रियेभ्यः स्वस्वस्थाने यत् स्थापनं भवति स्वस्थाने स्थापनं भवति तस्य नाम धारणा यो मनसि देवताया भावः स्यादस्य मन्दिरः सम्यक् अत्र यतो हि प्रणवोपास्तो समर्पकत्वेन धारणा ध्यान प्रत्याहार इत्यादीनाम् उपादेयता वर्तते अत एव अत्र किञ्चित् पातञ्जलानां परिभाषातः किञ्चित् अत्र वैलक्षण्यं भवति तत्र भेदः प्रदीयते स्थानस्थापनकर्म एव धारणा तत्र देशबन्धचित्तस्य धारणा चित्तस्य देशबन्धादिभ्यः देशे बन्धनं यत् भवति देशबन्धचित्तस्य धारणं तद् अत्र न भवति किन्तु इन्द्रियाणां स्वस्वगोलकेषु इन्द्रियाणां स्वस्वविषयेषु विषयाणां मनसि स्थापनं भवति धारणा यो मनसि देवताया भावः स्यादस्य मन्त्रिणः सम्यक् तत्र प्रोक्तं शिवसूत्रे चित्तं मन्त्रः चित्तं मन्त्रिणः सम्यक् मनसि देवता भावः स्यात् अर्थात मंत्रस्य तत्प्रतिपाद्यस्य देवतायाः और ये अनुष्ठातुः उपासकस्य सर्वदा ये त्रिविधं यद्वा षड्विधं ऐक्यम् अभिप्रेतम् संस्थापयेच्च तत्रेत्येनं ध्यानं विदन्ति तत्त्वविदः ध्यानं नाम मंत्रिणः सम्यक् मनसि देवताया भावः भवति ध्यानं तत्र प्रत्ययैकतानता ध्यानम् इत्यत्र प्रत्ययः भवति प्रणवार्थः प्रत्ययः नाम अर्थः अर्थजपस्तदर्थभावनं प्रणवस्य अर्थभावनम् एव अत्र ध्यानं भवति सत्तामात्रं शुद्धं नित्यमपि निरञ्जनं च यत्रोक्तं तत् प्रविचिन्त्य च तस्मिंश्चित्तलयाख्यात्मादिरुद्दिष्टः अङ्ग अष्टाङ्गैरिति कथिते पुनराशो निगृहीते अरिरात्मविदा कृत्वा शोषणदाहनप्लावन् भेर्यं शोधिते देहे चिन्ताकन्दित चतुर्विंशति श्लोकपर्यन्तम् एक एव प्रकरणं चलति अष्टाङ्गयोगैः पुरा यत् कामक्रोध इत्यादीनां प्रणवोपास्तौ यद्वा आत्मसाक्षात्कारे प्रत्यक्षचेतनादिगमे ये प्रतीपाः सन्ति प्रतीपानाम् विघ्नानि सन्ति तेषाम् अन्तरायाणाम् अभावश्च अन्तरायाणाम् अभावाय अष्टाङ्गयोगस्य कुर्यात् यदि तद् यन्नैवं तन्नैवं यदि तत्र विघ्नादिभिः न बाध्यते प्रणवजपेनैव विघ्नान्यपि अपगच्छन्ति प्रणवजपेनैव प्रणवोपास्तो यानि विघ्नानि आयान्ति ते सर्वेपि तानि अपि प्रणवोपासनया एव सर्वे अपगच्छन्ति अष्टाङ्गैरिति कथिते पुनराशु निगृह्यते अरिरात्मविदा आत्मविदा आशु हरिः अर्थात पुरा अस्य प्रकरणस्य आरम्भे यत् प्रोक्तं यत् पृथक्चेतनादिगमे स्वात्मा भेदेन अभ्युपगमे ये प्रतीपाः सन्ति कामादिदोषाः ते आशु एव आत्मविदा निगृह्यन्ते आत्मविदा तृतीया वर्तते आत्मविदा आशु निगृह्यते तदनन्तरं शोषणदाहनप्लावनभेदेन शोधिते देहे
पंचाशद्विर्मात्रका भेदेर्विधिवत् समायात् समायमेत प्राण समायमेत आयमेत प्राणान् तदनन्तरं प्राणाय तत्र अवलोक्यते प्राणस्य इदानीं यासां मित्रा वरुणसदनात् उच्चरन्तीं त्रिषष्टिं वर्णानत्तप्रकटकरणैः प्राणसङ्गात् प्रसूता चतुष्षष्टि वर्णानां मूलाधारे जीवरूपेण सा जीवकलया इदानीं भगवान् प्रविष्टः तेन स एव वामा ज्येष्ठा रौद्री अम्बिका इति रूपेण मूल नव नवस्त्रिकोणात्मकं रूपं तत्र विभरति ततः उपरि गच्छन् स एक किमासीत् यासा मित्रा वरुणसदनं भवति प्राणापानयोः सन्धिस्थानं प्राणापानयोः सन्धिस्थानात् वर्णानाम् उत्पत्तिर्भवति अर्थात् वर्णस्वरूपिण्या भगवत्याः पराम्बिकायाः तत्र आविर्भावः प्राकट्यं भवति ततः उपरि भवति अग्नेः स्थानम् अग्नेरुपरि भवति बुद्धिः तो बुद्धि इत्यस्मिन् भवति मध्यमा दशा सैव पश्यन्ति दशा यत् शब्दार्थयो सा किं वर्तते सर्वदा संहतक्रमः सूक्ष्मा वा घनपायिनी पश्यन्ति दशायां शब्दार्थयोः अविनाभावः ऐक्यलव्यं पार्थ अपार्थक्यं भवति अर्थभृगलवत् परायां केवलं उभयोः सामरस्यं भवति शब्दार्थयोः साम केवलं शुद्ध सुसंविदाकारतया अवस्थानं भवति पराच परमेश्वरेण अविनाभूता एवं क्रमेण प्रणवः भवति तेषां मूलं प्रणवः भवति ओङ्कारेण सर्वा वाक् सन्तृण्णा ओङ्कारात् 50 मात्राणां यद्वा संयुक्ताक्षरान् आहत्य भवति 64 मात्राः 50 मात्राभेदैर्विधिवत् समायमेत प्राणः यतो हि अनिलः चिदग्निः प्राणः और 50 मात्रिका एतेषाम् अन्योन्य संभव किं भवति अन्योन्याश्रयत्वं वर्तते अत एव सर्वादौ किं कुर्यात् देहस्य शोधनं कुर्यात् तत् कथं भवति शोषणदाहन प्लावनभेदेन शोषणं कथम् अस्य मन्त्राः सन्ति अग्रे भूतशुद्धि इत्यादि प्रकरणे ये भवता श्रीद्योपासक श्रीचक्रार्चनस्य पूर्वं तु सर्वेभ्यः करणीय अवश्यमेव करणीयं किन्तु प्रणवोपासनौ यदानीं केवलं प्रणवस्य उपासना विधीयते तदानीमपि एतेषां भूतशुद्धिः इति भवति साधारणतया तु शरीराकारभूतानां यत् विशोधनम् अव्यक्तं भूतसम्पर्कात् भूतशुद्धिर्यं पृथिवी अप्तेजवायु आकाश तेषाम् अन्योन्यस्मिन् प्रलापने कृते सति एतेषां सर्वेषां क्व भवति लयः महत्तत्वस्य अहङ्कारे त्रिविधाहङ्कारे अहङ्कारस्य महत्तत्वस्य अव्यक्तात् परतरः परमात्मनि स्वात्माभेदेन तत्र अवस्थानं कृते सति एतेषां पुनः ब्रह्मणो अव्यक्तम् अव्यक्तात् महात्मा यतो अहङ्कारात् पञ्चतनमात्राणि इति पञ्चतनमात्रैव अखिलं जगदिति क्रमेण पुनः सृष्टिर्भवति साधारणतया किन्तु शोषणः यत्र विस्तरः अस्य वर्तते हृदयात् जीवचैतन्यं सहस्रारं नीत्वा तत्र परमेश्वरेण ऐक्यं विधाय तदनन्तरं शरीरं संकोचशरीरे कारणशरीरम् और मायीयम् अर्थात सूक्ष्म शरीरम् और आणवम् अर्थात स्थूल शरीरम् एतान् आहत्य येषां विधानं किं भवति सूक्ष्म संकोच शरीरं तत्र यं यं बीजम् उच्चार्य यं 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 इति षोडशवारं कतिचिद्वारम् उच्चार्य संकोच शरीरं शोषय स्वाहा इति कृत्वा संकोच शरीरं अनुक्रियते शोषणं क्रियते यदा शुष्कं भवति ये उपलं किं भवति यस्य उपल जानाति उपल ये गोमयेन किं निर्मीयते इन्धनं गोसा इति देशभाषायां तस्य शोषणं भवति
तद्वदेव सूक्ष्मशरीरस्य सङ्कोचशरीरस्य शोषणं भवति। तदनन्तरम् अस्य भवति दाहनं। तो रम बीजं वह्निबीजम् सञ्चिन्त्य 12 रम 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 इति सङ्कोचशरीरं दह दह पच पच स्वाहा अनेन मन्त्रेण रक्षोति शरीरं। भस्मीभवति। सङ्कोच यदा भस्मपिण्डं भवति तद्वदेव सङ्कोचशरीरं भस्मीभूतम् इति भावयति। तदनन्तरं परशिदाहनं, तदनन्तरं प्लावनम्। वं बीजम् अमृतबीजम् उच्चारयन् सहस्रारात् किं भवति, अमृतस्य स्रावः भवति। वं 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 सङ्कोचशरीरम् आप्लावयेत्, प्लावनम्। आप्लावनेन तदनन्तरं भवति परमदिव्यशाम्भवशरीरम् उत्पादय स्वाहा। सङ्कोचशरीरस्य सङ्कोचे विगलिते तदनन्तरं परमदिव्य शाम्भवशरीरं शुद्धचैतन्यात्मकं शाम्भवशरीरम् उत्पद्यते। तदानीं तदनन्तरं भवति जीवसहस्रारात् जीवचैतन्यं पुनः शरीरे स्थाप्यते। अवतर शिवपदा हृदयकमलम् उल्लस उल्लस ज्वलज्वल प्रज्वल प्रज्वल आं ह्रीं क्रों इत्यादि मंत्रोच्चारणपूर्वकं पुनः स्वहृदये जीवचैतन्यं स्थाप्यते। तदनन्तरं प्राणस्य प्रतिष्ठा भवति। अस्य नाम भवति देहस्य शोधनम् अथवा वैकल्पिकेन। एतावता अष्टांगैः प्राणायाम आसनम् आरभ्य यमनियमादीनारभ्य और समाधि पर्यन्तेन अष्टांगेन प्रणवोपास्तौ समर्पकत्वं भवति। अच्छा, अत्र अवलोक्यताम्, अस्माभिः अस्य पूर्वं कश्चित् ग्रन्थः पठितः, तन्त्रग्रन्थः अस्माभिः अधीतं न वा? तस्मिन् ग्रन्थे सर्वादौ किमासीत्? अष्टांगयोगः, तदनन्तरम् आसीत् धारणा, तत्र ध्यानं न स्वच्छन्दतन्त्रे अन्यत्र कस्मिंश्चित् वा मृगेन्द्रतन्त्रे। मृगेन्द्रतन्त्रे धारणा नास्ति, ध्यानं वर्तते, तदनन्तरं वर्तते समाधिः, तदनं वर्तते किं जपः, भावना, अर्धभावना वा विमर्श प्रत्यवमर्श। तद्वत् इहापि अत्र वैकल्पिकेन वर्तते। यदि देहशोषणं क्रियते अनेन शोषणदाहनप्लावन इति भेदेन शरीरस्य शोधनं क्रियते, तर्हि अस्य उपरितनस्य अष्टाङ्गयोगस्य आवश्यकता अत्र नास्ति। यदि अष्टाङ्गयोगेन, तत्र अष्टाङ्गयोगस्य मुख्यं प्रयोजनं यत्र केवलं प्रत्यक्षचेतनादिगमः अपेक्षते तज्जपस्तदभावनम् इति सूत्रानुसारी, तो तत्र केवलं शोषणदाहनप्लावन इत्यादिभिः स्वशरीरे दिव्यत्वम् आधाय शरीरस्य शोधने नैव तत्र कार्यं सिद्ध्यति। किन्तु यत्र अन्तरायाः सन्ति, यत्र केवलं प्रत्यक्षचेतनादिगमः वर्तते, तत्र वैकल्पिकेन अथवा शोषणदाहनप्लावनभेदेन शोधिते देहे इति श्लोकेभ्यः यत् उपायः, यः उपायः निर्दिष्टः स एव अनुसर्तव्यः। किन्तु यत्र अन्तरायाणाम् अतिरेकः वर्तते तत्र अष्टाङ्गयोगस्य, तत्र लिखितं स्वयं महर्षिपतञ्जलिना लिखितम्, अष्टाङ्गयोगानुष्ठानेन अशुद्धिक्षये अज्ञानदीप्तिर्विवेकख्यातेः। तत्र ज्ञानस्य दीप्तिर्भवति और विवेकख्यातिर्भवति। यद्वा इदानीं सम्यक् न स्मर्यते, किञ्चित् भवता स्मर्यते रामचन्द्रमहाभाग? विवेकख्यातिर्ज्ञानदीप्तिः आज्ञानदीप्तिर्विवेकख्यातिः इति वा? आज्ञानदीप्तिर्विवेकख्यातिः। तेन ज्ञानस्य सम्यक् उद्दीपनं भवति, विवेकख्यातिश्च जायते, उत्पद्यते। तत्र तेन विवेकख्यात्या सर्वेपि आरातयः अर्थात् कामादिदोषाः अपगच्छन्ति। तो 50 मात्राभेदैर्विधिवत् समायमेत प्राणान्। 50 मात्रकाभेदैः विधिवत् प्राणान्
समायमे प्राणानाम् आयाम प्राणायामं कुर्यात्। तत्र एकः हठयोः प्रदीपिकायां सगर्भः सबीज निर्बीज इत्यादि प्राणायामस्य भेदाः प्रोक्तः। सकलः निष्कलः इत्यादि तत्तन्त्रे अस्य भेदः वर्तते। अत्र 50 मात्रका भेदै विधिवत् प्राणायामम् आचरेत्। तद्कथं पंचाशदात्मकोऽपि च कला प्रभेदेन तार उत्तिष्ठः तावन्मात्रायमानात् कलाश्च विद्युता भवन्ति तत्त्वविदा। सत्त्ववेत्तारः ये उपासकाः तेभ्यः 50 कला प्रभेदेन तार उत्तिष्ठ। ब्रह्मणः कला 10, विष्णोः 10 कला, रुद्रस्य 10 कलाः, ईश्वरस्य ये सीता किं भवति सीता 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 पीता सीता पीता सीता असिता और अरुणा एवं चतुर्विधा कलाः भवति बिन्दोः। तदनन्तरं निवृत्तिम् आरभ्य निवृत्ति प्रतिष्ठा विद्या शांति इत्यादिकम् आरभ्य पूर्णामृतापर्यन्तं सदाशिवस्य कला भवन्ति। अत्र भवति अकारादि मात्रकाणां स्वराणाम् और ककारम् आरभ्य क्षकारपर्यन्तानां वर्णाक्षराणां तत्र आहत्य कति भवन्ति 30 40 और षोडश। तो आहत्य सर्वापि कला प्रणवस्य अकार उकार मकार अर्धमात्रा नाद इत्यादीनां 30 चतुः षोडश इति आहत्य 50 कलाः भवन्ति। 50 च कला प्रभेदेन तार उद्दिष्टः। तारः एक एव तारः 50 कलासु व्याप्तः सन् तत्तद् वर्णाक्षरादिरूपेण आविर्भवति। तावत् मात्रायमनात् मनात् कलाश्च तावत् मात्रायमनात् कलाश्च विद्यता भवन्ति। तत्र यदानीं प्राणायामः क्रियते तत्र सूर्यस्य कला क्व भविष्यति दक्षिणे पिङ्गलायां। यानी पिङ्गलाया रेचकं क्रियते पूरकं क्रियते सौरीकला तदानीं भाव्यन्ते 12 कला। यदानीम् इळया पिङ्गलया क्रियते षोडशकला। इदानीं कुम्भकेन ईश्वरस्य 40 कला रेचकेन षोडशकला। तो एवं मात्रायमनात् 50 मात्राणां प्राणानां तत्तत् नाड़ी संबंधेन और रेचक पूरक कुंभक इति समन्वयेन एवं भवति कलाश्च विद्यता भवन्ति तत्त्वविदा। सर्वापि प्रणवस्य कलाः मातृकाक्षररूपिण्यः प्राणेन विद्यताः भवन्ति। एकं पादमधः कला विन्यसूरो तथेतरं ऋजुकायो विषेद्योगी वीरासनमुदारतम्। अत्र वीरासन इत्यादि प्राक्तनेन सम्बन्धः अथवा इति इत्यनेन उपायान्तरम् आह। उपायान्तरं ये भूतशुद्ध्यर्थं तु ये अस्य बहु 50 मात्राधारणे अस्य पूर्वं तत्र बिन्दुनादावर्तनार्थं तदन्तं प्रणवम् आवर्तयेत् इति सकलीकरणं। ये सर्वादौ भवति शोषणं दाहनम् आप्लावनं तदनन्तरं सकलीकरणं 50 तत्र 50 किं भवति कालाग्निकोटिरुचिमं वषडध्वशुद्धौ आप्यावने च भवति मूर्धौ गरुष्टिं श्यामां घनस्तनतटां सकलीकृतौ च ध्यायन्तेव जगतां गुरवो भवताम्। एवं शरीरस्य शोधनं कृत्वा प्राणायामस्य और प्रणवस्य कलाभिः समन्वयं अनुसन्धानपूर्वकं ये प्राणायामं कुर्वन्ति तेषामपि ये भूतशुद्धिः जायते। तत्र यद्यपि मूले उपायान्तरं लिखितम् अथवा इति लिखितं तथापि अस्य वैकल्पिकेन पक्षान्तरं भूतशुद्ध्यर्थे प्राणायामे पक्षान्तरं दर्शयति अथवा इति पूर्वोक्त प्राणायामेनापि भूतशुद्धिर्भवति। तो यद्यपि प्राणायामेनापि भूतशुद्धिर्भवति
तथापि प्राणायामे पक्षान्तरं केषाञ्चित् मते तत्स्थ रेचकादीनां सृष्टिसंहार स्वात्मस्थितिरूपत्वात् भूतशुद्ध्यनन्तरं संग्रहेण सकलीकरणप्रकारं माह पञ्चाशद्भिः शोषणं शोषणं दाहनम् आप्लावनम् इत्यस्य अनन्तरं सकलीकरणं भवति यथास्माभिः प्रोक्तं ये परमदिव्यशाम्भवशरीरम् उत्पादय स्वाहा इति मन्त्रेण परमदिव्यशाम्भवशरीरस्य उत्पत्तिरेव सकलीकरणम् तस्य सकलीकरणप्रकारे विधिवत् अकारादित्रयं प्रत्येकं दशमात्रं धारयेत् बिन्दुं चतुर्मात्रम् अकारादित्रयम् अकारः दशमात्रम् उकारः दशमात्रं मकारः दशमात्रं कथं दशमात्रं यतोहि प्रणव अकारस्य दशकला ब्रह्मणः उकारस्य विष्णोर्दशकला मकारस्य शिवस्य दशकला बिन्दुः चतुर्मात्रं बिन्दुः चतुर्मात्रं बिन्दुः चतुः कला नादं षोडशमात्रं नादः सदाशिवस्य षोडशकला भवन्ति तत्र बिन्दुनादावर्तनार्थं तदन्तं प्रणवमावर्तयेत् एवम् एकवारम् अकार प्रणवस्य उच्चारणं कृते सति प्राणायाम पूर्वकं प्रणवस्य यदानीम् उच्चारणं क्रियते तो तदानीम् एकस्मिन्नेव उच्चारणे प्राणस्य एकवारम् एव सञ्चारे 50 मात्रकाक्षराणाम् आवृत्तिः स्यात् अनेन किं भविष्यति 50 मात्रा धारणे विप्रतिपत्तिं माह प्रतिपत्तिं माह 50 तत्वविदा तो तत्वविदा ये तत्व संख्यायां संख्यायमानात् तत्त्वानि च विधृतानि भवन्ति इति सूचितम् तत्त्व संख्यायमानत्वात् तत्र तत्त्वानां संख्यात् यद्यपि चतुर्विंशति तत्त्वानि सांख्योक्तानि सन्ति किन्तु तथापि यदानीं पञ्चप्रणवः तत्र 37 तत्त्वानाम् एव अत्र उल्लेखः भवति तत्त्वधारणायां पृथिव्यादिसम्बन्धतत्त्वसङ्ख्यानुसारेण अकारादिक्रमः वर्धनीयम् पृथिवीम् आरभ्य प्रकृतिपर्यन्तं 24 भवन्ति 25तमः पुरुषः तो प्रकृत्या अतिरेकेण भवन्ति पञ्चकलाः कञ्चुकपञ्चकं तेषु भवति एवम् आहत्य 30 कलाः और कञ्चुकोत्तीर्णः अर्थात् विद्यामारभ्य शिवपर्यन्तानां पञ्चानां शुद्धध्वनां शुद्धतत्त्वानां भवति आहत्य षट्त्रिंशत् संख्या एवं प्रणवे 37 तत्त्वानाम् अपि समन्वयं कुर्वाणः प्राणायामं कुर्यात् चेत् तस्य भूतशुद्धिः भवति तो अत्र एवं वैकल्पिकेन यदि स्यात् उपायान्तरेण अत्र उपायान्तरः प्रोक्तं तत्र अष्टाङ्गयोगस्य बहु आवश्यकता नास्ति गोशब्दो गिरिवर्धते सनियतं योगं विना सिद्ध्यति गोशब्दः गिरि अर्थात् सहस्रारे पद में गोवाण्याः गोशब्दः वर्तते तो गोशब्दो गिरिवर्तते सुनियतं योगं विना सिद्ध्यति तत्र साधारणपाठे योगं विना विनैव योगानुष्ठानेन योगस्य सिद्धिर्भवति तत्र किं रामचरितमानसे वर्तते एहिते तव सेवक होत मुदा मुनि त्यागत जोग भरोस सत्यवाचारि सत्यः मुनयः तत्त्ववेत्तारः मनस्विनः योगं न आश्रयत् यतो हि योग यद् भगवत् कृपया यत् साध्यं तत्र हठात्कारेण किमपि योगादिभिः बलात् तत् इतः अपि तेपि भागवतेपि ते कुयोगिनः मन्यन्ते असुतृपयोगिनामुभयतोऽप्यसुखं भवतः अनपगतान्तकादनधिरूढ पदात् भवतः मुनः तपांसि जहो किम् इति विचिन्त्य यदि न समुद्धरन्ति यतयः हृदि कामजटा दुरधिगम आत्मतत्त्वं द्विवेदी जानन्ति यदि न समुद्धरन्ति यतयो हृदि कामजटा
तो यावत् कामजटायाः उद्धारः यावत् क्रियते तावत्तु तावदष्टाङ्गमार्गस्य अनुष्ठानं श्रेयस्करम्। यदि ईदृशी बाधा नास्ति, साक्षात् तत्त्वात्मकम् एव प्रणवस्य प्रणवस्य आराधना क्रियते कैः तत्त्वविद्भिः तत्त्ववेत्तारः। तो तर्हि तेषां कृते केवलं शोषणं सङ्कुचशरीरस्य शोषणं दाहनम् आप्लावनं सकलीकरणं तदनन्तरं प्राणायामे प्राणः पञ्चाशत् मात्रकाभिः निगुम्बितः अन्वितः। कथं यथा सूत्रात्मा भवति, सूत्रात्मा लिंगशरीराभिमानी सूत्रात्मा शरीरे भवति, प्राणः और व्यष्टि शरीरे व्यष्टि शरीरे सूत्रात्मा भवति, लिंग शरीरे भवति सैव सूत्रात्मा सूक्ष्म शरीराभिमानी। तो एवं पंचाशत् मात्रकाणां प्राणानां समन्वयं विधाय ये प्राणायामं कुर्वन्ति अथवा प्राणात्मकं प्रणवम् उच्चारयन्ति, तस्य भवति देहशुद्धिः। तो एवं यथा यथा कथञ्चित् पूर्वमिडया वदनं विचिन्तयेद् धूम्रानिलं बीजं पठ्यतां बालक। ये पूर्वमिडायां वदने विचिन्तयेत् धूम्रमानिलयं बीजं तेनागतेन देहं प्रकोशयेत् शान्तराधिकरचरणं पिङ्गलया प्रतिमुच्येत् तथैव कार्षार्णवेन दत्तरुचा प्रतिदह्य पूर्वविधिना मुञ्चेन्नेशाकरेण सुसितेन सम्पूरयेत् सुधामय जलशीकर वर्षिणा तनुं सकलां निर्माय मानसेन च परिपूर्णमना स्थिरं भूयात्। परिपूर्णमना शिरं भूयात्। एवं इडया वदने विचिन्त्य अनिलं बीजं परं ब्रह्म इति तेन आगतेन देहं शोधयेत्। अत्र देहम् इत्यनेन सङ्कोचशरीरम् इव स्यात्। नो चेत् सर्वं शरीरं भावनया यद् दह्यते तत् शरीरं स्थूलं शरीरं न दह्यते। शरीरस्य एवं भाव्यते यत् सङ्कोचशरीरं यथा ज्ञानाग्निना दग्ध ज्ञानानि दग्धकर्माणं तत्र अंगारादिभिः करपादादि दाहवत् तत्र दाह न भवति, संकोचशरीरस्य शोषणम्। तो ये अधीतम् अस्माभिः एनां प्रक्रियां संक्षिप्य त्रिः परिपूर्णमना स्थिरं भूयात् इति इत्यन्तम् अस्य पुनः एकवारं संक्षेपेण सङ्गृहीतम्। सुजीर्णमितभोजनः जीर्णमितभोजना सुखसमाप्तनिद्रादिका सशुद्धतलसद्गृहे विरहिते च सीतादिवि पटाजिनकृशोत्तरे सुविशदे च मृद्वाकने निमीलितविलोचना प्रतिविशेत् सुखं प्राङ्मुखः। प्रतिविशेत् उपविशेत्। प्राङ्मुखः पूर्वाभिमुखः सन् सुजीर्णमितभोजनः पचेलम तत्र यद् भोजनादौ तत्र तन्द्रा न स्यात्, अतिभोजनेन चित्ते चाञ्चल्यं न स्यात्। सुजीर्णभोजनं मितभोजनं अष्टौ ग्रासा मुने प्रोक्ता। किं वर्तते? अष्टौ ग्रासा मुने प्रोक्ता वनस्थस्य जो षोडश एक कुक्कुटाण्ड प्रमाणम् अष्टौ ग्रासाः भवन्ति मितभोजनं। यद्वा यस्य कृते यावत् भोजनं विधीयते धर्मशास्त्रे योगशास्त्रेषु तावत् सुजीर्णं मितभोजनं सुखसमाप्तनिद्रादिकः। निद्रादिकम् गीतायां किं श्लोकस्य संग्रहश्लोकः वर्तते, युक्ताहारविहारस्य योगो भवति दुःखः, युक्तस्वप्नावबोधस्य युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। तो एवं युक्तः सुखसमाप्तनिद्रादिकः शुद्धतल सद्गृहे विरहिते च शीतादिभिः। सद्गृहे यत्र सद्गृहे इति युक्ते यत्र राजभटादीनां चौरतस्करादीनां यद्य सर्पवृश्चिकलूता
सिंहयाघ्रादीनां यत्र प्रवेशः न भवति तद्भवति सद्गृहे स्वच्छे न तु चक्षुपीडने मनोहरे न तु चक्षुपीडने एवं विधे अतीव मनोहरे गृहे कुटजे गुहा अरण्यादौ तत्र विरहिते च शीतादिवि अतिशीतं न स्यात् अति ग्रीष्मम् उष्णम् अपि न स्यात् एवं विधे ध्यानकुटीरे पटाजिन कुशोत्तरे सुविशदे च मृदुवासने सुविशदे आदौ पटं वस्त्रं न आदौ कुशा तस्योपरि अजिनं चर्मादिकं तस्योपरि वस्त्रम् एवं सुविशदे मृदुवासने निमीलितविलोचनाः निमीलितविलोचनाः नेत्रे निमील्य प्रतिविशेत् सुखं प्राङ्मुखः अति प्रतिविशेत् विष इति स्वयं स्व आत्मतत्त्वे प्रतिविशेत् इत्यस्य वा अर्थः तत्र लयं कुर्यात् यद्वा प्रतिविशेत् उपविशेत् प्राङ्मुखः सुखम् उपविशेत् प्रसारितं वामकरं निजाङ्गे निधाय तस्योपरि दक्षिणं च एवं भवति अस्य नाम क्वचित् द्रोणमुद्रा भवति क्वचित् अंजुलिमुद्रा भवति द्रोणमुद्राव्यस्य नाम भवति तो एवं वामकरं पर्यङ्के संस्थाप्य तस्योपरि दक्षपादं संस्थाप्य दक्षकरं संस्थाप्य ऋयुः त्रिणुतः स्थाप्य समं शरीरम् इत्यादि भूत्वा अवहितेन्द्रियसञ्चारः सन् आधारम् अत्यन्तसमं स्मरेत् स्वम् तो एवं मूलाधारम् अत्यंत समम स्वकीयं मूलाधारम् अत्यंत समम संस्मरेत् मूलाधारे तत्र मूले स एष जीवो विवर प्रसूतिः मूलाधारात् एव जीवस्य विवरः तस्य प्रसवः भवति स एष जीवो विवर प्रसूतिः प्राणेन घोषेण गुहां प्रविष्टः स एष जीवो तत्र उपनिषद्वाक्यं वर्तते सैषा विधृतिर्नाम त्वा एतद्द्वारा प्रापत्यत तो जीवात्मा गन्ध किं वर्तते जीवेन आत्मना प्राविशानीते ईश्वरः जीवकलया प्रविष्टः भगवान् प्रवेशः तु ब्रह्मरन्ध्रात् भवति किन्तु मूलात् तस्य उपरि सञ्चारः भवति स एष जीवो विवरप्रसूतिः प्राणेन घोषेण गुहां प्रविष्ट गुहायां तत्र नादस्य आरम्भः भवति मूलचक्रे प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मं पैत्यरूपं मनोमयं रूप स्वाधिष्ठाने और मणिपूरके भवति मनोमयं सूक्ष्मं पैत्यरूपं मात्रा स्वरः वर्ण इति स्थविष्टाः वैखरी पर्यन्तं कंठातो उपरि तत्र वाक् इत्यस्य करणेन्द्रियेभ्यः करणेन्द्रियाणां संसर्गेण वैखरी वाग्रूपेण स एव जीवः आविर्भवति रजुप्रसन्नोऽवत् बहिरेन्द्रियः सन् आधारमत्यन्तसमं स्मरेत् स्वं तन्मध्यगतं प्रणमम् आधारे मूलाधारे प्रणवं संस्मरेत् प्रणवस्थं बिन्दुमपि च बिन्दुगतम् आदौ प्रणवस्य कति मात्रा भवन्ति त्रिमात्रा अकार उकार मकार और अर्धमात्रा भवति तो अर्धमात्रा कुंडलिनी शक्तिः सार्धत्रिवलयाङ्किता स्वयंभूलिङ्गं परिवेष्ट्य स्वमुखेन सुषुम्ना नाड्याः ब्रह्मनाड्याः मुखं पिदति मूलाधारे स्वपिति अस्यायमेव अर्थः अकार उकार मकार और अर्धमात्रा इति तावत् प्रसुप्ता यदानीं सा जागर्ति तदानीं यथा सर्पाहत किं दण्डाहत उरगी दण्डेन आहता उरगी उत्थाति उत्थिता भवति उपरि गच्छति फूत्कारं च करोति एवमेव कुण्डलिनी शक्ति गुरुवदिष्ट उपायेभ्यः जागरिता नादात्मना अभिव्यञ्जते स च नादः
50 वर्णाक्षरान् व्याप्नोति इति सदैव मनसि स्थावनीयम्। तो नादं विचिन्त्य धनमध्यगतं प्रणवं प्रणवस्थं बिन्दुमपि च बिन्दुगतम्। बिन्दुगतं नादं नादस्य उपरि तारः यथावदुच्चार्य सन्नयेत् सुषुम्णान्तं। तो नादेन तत्र यथावत् उच्चारणं कृत्वा सुषुम्नानाड्याः नाड्याः मध्ये तं नादं सन्नयेत्। अनवध्यगतं शुद्धं शब्दब्रह्मातिसूक्ष्मतन्तुनिवम्। सुषुम्नानाड्याः अभ्यन्तरे शुद्धं शब्दब्रह्मा वर्तते, अतिसूक्ष्म तन्तुनिवम्। विशेषूर्णेव लक्ष्यते। श्रीमद्भागवते सप्तमे स्कन्धे वर्तते। विशेषूर्णेव लक्ष्यते। एवं कृत्वा त्रिश्रवणं नाडीनां शोधयेत् वर्तमं पूररेचककुम्भके। तत्र मासाद् अर्वाग्जितानिलः किम् एक मास पर्यन्तम् एवं प्राणायामादिभिः सा विशेषूर्णेव लक्ष्यते। तस्य सूक्ष्मनाड्याः दर्शनं भवति। कथं भवति? सूक्ष्मनाडी यथा विषाण इति कमलदण्डे तन्तुः वर्तते, तादृशी अतीव सूक्ष्मनाडी मूलाधारात् सहस्रारपर्यन्तं वितता वर्तते। तस्य मध्ये शब्दब्रह्म अतिसूक्ष्मतन्तुसन्निभं वर्तते। तेजस्मरे च तारात्मकम् अपि मूलं चराचरं सदा। तो एवं अकार उकार मकार तस्य तुर्वती अगमात्रा तस्य उपरि नादः सुषुम्नायाभ्यन्तरे नादात्मनां नादं नीत्वा तस्य तेनैव मार्गेण शब्दब्रह्मणः अभिव्यक्तिर्भवति। शब्दब्रह्मा च अतीव सूक्ष्म विशेषूर्णेव लक्ष्यते इति अतिसूक्ष्मतन्तुनिभं भवति। और तेजस्मरे च तारात्मकमपि। तदनन्तरं सूर्यतेजः और किं भवति वह्नितेजः, चन्द्रतेजः, वह्नितेजः, तदनन्तरं भवति तारात्मकम्। तारात्मकं तेजं तत्र संस्मरेत्। सुषुम्नायाः अभ्यन्तरे संसर्पतः शब्दब्रह्मणाभ्यन्तरे चराचरात्मकस्य जगतः मूलं वर्तते। एवं भावयेत्। तो शोषणप्रकारं प्रोक्तं कार्षानवेन इति पिङ्गलाद्वारेण हृदयदेशस्थग्निमण्डलं प्राप्तेन इत्यर्थः। कृशानुः कार्षानवः, कृशानु इत्यस्य कृशानुर्भवः कार्षानवः, ये साधु व्युत्पत्ति साधु वर्तते। राम सब जी जी पंपद परमंते साधु साधु पंपद कार्षानवः कृशानोः भवः कार्षानवः कार्षानुः तेन जी संपद सत्यं यद्वा आगमेषु ईश्वर ऐश्वरपाठः अपि बहु चलति। यद्यपि व्याकरणविदिषा साधितुं न शक्यते अपानि निर्वचनम् निर्वचनं, तथापि यथा वैदिकेषु आर्षपाठः मन्यते तद्वदीयापि आगमिकाः ऐश्वरपाठः इति स्वीकुर्वन्ति। कार्षानवेन पिङ्गलाद्वारेण हृदयदेहस्थग्निमण्डलेन प्राप्तेन कुक्षिमुध्यगतं। तदनन्तरम् अत्र कुक्षिमध्यगतं महापातकपञ्चाङ्गं पादकोपाङ्गसंयुक्तम् उपादकरोमाणं कृष्णवर्णं पापुरुषं स्वतनुं वा संश्रोत्य सन्दह्य वङ्कारेण प्लावनं कार्यमित्याह नैषाकरेण निशाकरेण चन्द्रमसा इडामार्गेण द्वादशान्तस् अमृतमण्डलेन पूरककाले बीजस्य मण्डलस्य वं बीजस्य ऐक्यं सञ्चिन्त्य प्लावयेत्। अत्र वह्निबीजं सौरबीजं चान्द्रबीजं प्रयुज्य पूरकरेचककुम्भकादिभ्यः दहनं शोषणं दहनम् आप्लावनम् इति क्रियते।
यथा पुरा प्रोक्तं तत्र जीवचैतन्यं दार्ढशान्ते नीत्वा तत्र कृष्णवर्णपापपुरुषस्य तत्र कल्पना नास्ति। यङ्गुष्ठमात्रं पापपुरुषः वामकुक्षौ भवति, तस्य मुखं उपपादकम्, उपाङ्गः उपपादकानि, रोमाणि कृष्णवर्णम्, अत्र रक्तवर्णं लोहितवर्णं भवति धर्मशास्त्रादौ। धर्म कृष्णवर्णं पापपुरुषं, तत्र पापपुरुषं स्वतनुं वा इत्यत्र आगमाग्रे भेदः वर्तते। स्वतनुं वा संशोध्य स्वतनुं च संशोध्य संकोचशरीरेण सह तं पापपुरुषम् अपि दत्त्वा क्वचित् केवलं पापपुरुषम् एव सन्दहेत। एवमपि त्रिप्रकाराः उपायाः सन्ति। तत्र वैकल्पिकेन यतोहि सर्वेपि उपायाः एकैकं कृत्वा नानुष्ठीयन्ते, अत एव गुरुक्रमम् अनुसृत्य येन गुरुणा यस्मै यः उपायः निर्दिष्टः तमेव अनुसरन् तेन देहशुद्ध्यादिकं करणीयम्। योगप्रयोगे अवस्था देशादिनियम आह। यदि केवलं प्रत्यक्षेतनादिगमः क्रियते, केवलं स्वात्माभेदेन अप्युपगतम् एव तत्र चित्तलयः क्रियते ब्रह्मणि प्रत्यगात्मनि, तत्र देशकालादिनियमः नास्ति। यत्र एकाग्रता तत्राविशेषात्। एतद् ब्रह्मसूत्रे वर्तते। आदित्ये उद्गीत उपासनायाम् एवं लिखितं, तत्र यत्र एकाग्रता तत्र आसीनः सम्भवात्। आसीनाद्यधिकरणे आसीनः आत्मचिन्तनम् आसीन एव कुर्यात्। स्वात्माभेदेन यः सूर्यमण्डले उद्गीतः यद्वा सूर्यमण्डलान्तर्गतपुरुषः यत् संहितायां वर्तते, योऽसावसौवादित्ये पुरुषस्सोऽहमस्मि किं पूषन्नेकर्षे यमसूर्य प्राजापत्य व्यूह समूह व्यूहरश्मीन् समूह तेजो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योऽसावसौवादित्ये पुरुषस्सोऽहमस्मि इति अरिक्तमण्डलस्थ पुरुषस्य स्वात्माभेदेन चिन्तनं यत्र क्वापि स्थितः स्यात्, किन्तु आसीन एव तिष्ठन् यद्वा धावमानः चलन्नेव आदित्यमण्डलस्य पुरुषस्य स्वात्माभेदेन उपासना न भवति। किन्तु पूर्वादिदिक्षु दिशानाम् अत्र आग्रहः नास्ति। यत्र एकाग्रता तत्र विशेषात्। यत्र एकाग्रता तत्र विशेषात्। योगप्रयोगे किन्तु योगप्रयोगे तु दिशा पूर्वं प्रोक्तं प्राङ्मुखः उपविशेत् किमासीत् प्रतिविशेत् सुखं प्राङ्मुखः निमीलितविलोचनः प्रतिविशेत् प्राङ्मुखः पूर्वाभिमुखः सन् योगाभ्यासं ध्यानाद्यभ्यासम् आरभे। योगप्रयोगे अवस्थादेशादिनियमम् आह सुजीर्णेति। देशस्य प्रोक्तं नियमः देशादिनियमः प्रोक्तम्। इदानीं सुजीर्णः भोजनादिनियमः प्रोक्तं। तत्र योगी युञ्जीत सततम् एकाकी रहसि स्थितः यद्यव विगतभिः ब्रह्मचारी व्रते स्थितः तत्र ब्रह्मचारी व्रते त्रिश्रवणं भिक्षाटनम् इत्यादि गौणं भवति। ब्रह्मचर्य तत्र ब्रह्मणि अवस्थानं ब्रह्मणि यस्य ब्रह्मार्थात् वेदे चरणं तस्य वेदाभ्यासे अत्र ब्रह्म प्रणव एव वाच्यवाचक अभेदात् प्रणव एव ब्रह्मवाचकः प्रणवः प्रणव एव वाच्यः तत्र अवस्थितिः एव ब्रह्मचर्यम्। ब्रह्मचर्ये ब्रह्मचारी व्रते स्थितः त्रिश्रवण भिक्षाटनादि ब्रह्मचारिणां गौणं भवति। आपोषानि और किं भवति समिद्धं किं वर्तते आपोषानि आपोषणादिनियमाः भिक्षाटनादिनियमाः गौणाः भवन्ति। तो अत्र मुख्ये ब्रह्मचर्यवृत्तिः स्थितः योगी युञ्जीत सततम् एकाकी एकलः। तत्र ये इदानीं किं भवति ये बहु योगे ये भवतां मते योगः प्रतिव्यक्तिः एकेनैव अनुष्ठेयं यद्वा बहु चतुः-पञ्च सहस्रशः जनाः मिलित्वा यत् किमपि व्यायामादिकं कुर्वन्ति तस्य नाम योगः भवति। शर्मावाग They are showing only, sir. वो केवल शो करते हैं, वो योग नहीं है। हाथ पांव तोड़ते हैं, उन्नत सड़क का नट और उनमें क्या अंतर है?
का वेद एव न य एव आचार्य। नट नटवत् तद् योगः न भवति यदो युक्तं भगवता श्रीकृष्णेन स्वयं योगी युञ्जीत सततम् एकलः एकाकी एनाप्यसहायेन रहसि एकान्ते यत्र कस्यापि गमागमः न भवति तत्र स्थितः योगी योगं युञ्जीत। प्रणवस्थं बिन्दुं सुजीर्णो अल्पभूषि भुजि इत्यादि तु जातं। दीपशिखाकारं बिन्दुनादं च तत्प्रभाकारं संचिन्तयेत् इत्यतः यथावत् उच्चार्य। तो अलिविरुतिवत् अनयः यथा भ्रमराः गुञ्जायमानाः भवन्ति गुञ्जा भव भ्रमराणां जरीपाणां यथा गुञ्जारः भवति तद्वदेव अलिविरुतिवत् उन्मन्यन्तम् उच्चार्य। तत् उच्चारणं सुषुम्नाया आगमात्रायाः उपरि तु तत्र निरवयवत्वात् करपादादि मुख कण्ठतालु उरः ओष्ठ जिह्वा जिह्वा इत्यादिभ्यः उच्चारणं तु न सम्भवति। तो अत्र उच्चारणं नाम उपरि चरणम् अर्धमात्रायाः उपरि की अर्धमात्रा सृजिनी बिंदु रोधिनी नादनादांत शक्ति व्यापिनी समनी उन्मनी इत्यादि उन्मन्यन्तम् अलिविरुतिवत् यथा भ्रमराणां गुञ्जारः भवति तद्वदेव उन्मनी पर्यन्तम् उच्चार्य अर्थात् ध्वन्यात्मकं नादानुसन्धानं कुर्वाणः सुषुम्नात्मं सुषुम्नामध्यगं वा सर्वथा पित्तरश्लोकः। तो एतावता प्रणवस्य दीर्घ प्रणवस्य यद्वा पंचदशी कारमते दीर्घ घंटा निनादवत् दीर्घ प्रणवस्य उच्चारणं भवति अकार उदात्त अनुदात्त स्वरितः तत्र सूत्रं वर्तते उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः। तो उच्चैः उदात्तः तदनन्तरं नीचैः उदात्तः तदनन्तरं तृतीयमात्रायां स्वरितः सः तत्र आदौ उदात्तः तदनन्तरं मध्ये मध्यमः स्वरितः तदनन्तरम् अनुदात्तः एवं अस्य अग्रे भवति दीर्घघण्टा निनादवत्। घण्टायाः यादृशः नादः सर्वादौ तीव्रं भवति तारं तदानीं मन्द्रं तदनन्तरं किञ्चित् शनैः न्यूनं भवति और पश्चात् प्रविलीयते। एवमेव प्रणवस्य उच्चारणं क्रियते। तो तद्वत् अस्य प्रणवस्य उच्चारणम् अलिविरुतिवत्। अत्र अलिविरुतिः इति तु केवलं भ्रमरस्तत् केवलं तत्र दृष्टान्तमात्रं उन्मन्यनन्तम् उच्चार्य इत्यर्थः। यद्वा एक अलिविरुतिः एकः भवति भ्रामरी प्राणायामः तस्मिन् कर्णयोः अङ्गुली दत्वा अङ्गुष्ठं वा दत्वा और भ्रमरादीनां सदृशम् उच्चारणं क्रियते। भ्रमरोच्चारणं यथा भ्रमराः भ्रमराणां गुञ्जायमाना भ्रमराः यथा ध्वनिं कुर्वन्ति तद्वत् कर्णयोः अङ्गुली दत्वा एवमेव उच्चारणं क्रियते और शनैः तमेव नादात्मना परिणमय्य नादम् उपरितनासु कलासु मात्रासु नीयते। अलिविरुतिवत् उन्मन्यन्तम् उच्चार्य इत्यर्थः। सुषुम्नान्तं सुषुम्नाग्रं मध्यं वा सर्वदा उत्तरश्लोकः। उत्तरश्लोकः तारात्मकम् अपि मूलं चराचरस्य सदा तस्य यतो हि प्रणवस्य एव शब्दब्रह्मणः सकाशात् सृष्टिः उत्पद्यते और तस्मिन्नेव सृष्टौ व्याप्नोति शब्दब्रह्म और पुनः शब्दब्रह्म एव सम्पूर्णं सृष्टिप्रपञ्चं प्रविलीयते। एवं तादृशं प्रणवं भावयन् भावनां ध्यानं वा कुर्यात्। अग्रे पठ्यते ओंकारो गुणबीजम् ओंकारो गुणबीजं प्रणवक्तारो ध्रुवश्च वेदादि आदिरुमत्तो मपरो नामान्यस्य त्रिमात्रकस्य अस्य तु वेदादित्वाक्षरमनुनां प्रणवस्य पर्यायः कति जाता? एकः ओंकारः
द्वितीय गुणबीजम्, तृतीय प्रणवः, चतुर्थः तारः, पंचमः ध्रुवः, षष्ठः वेदादिः, सप्तमः आदिः, अष्टमः ऊमध्यः। ऊमध्य उकारः मध्ये यस्य इति ऊमध्य। अष्टमः नवमः मबरः, मकारः। अच्छा, आदिः एकः नाम, आदिः नाम अकार यस्य आदि, अतः प्रणवस्य नाम आदि। उकारः मध्ये यस्य इति ऊमध्यः, मकारः अपरः अन्ते इति मपरः। नवनाम दशनामानि, नामान्यस्य त्रिमात्रकश्च तथा। एवं प्रणवस्य ओंकारस्य त्रिमात्रकः इति आहत्य एकादश नामानि। अस्य तु तस्य तु वेदादित्वा कर्मणूनां प्रयुज्यते यथादौ योनिश्च सर्वदेहे भवति तथा स ब्रह्म सर्वसंवादः ऋक्च तदाद्यादेशात् तन्मध्यान्तं युज्यमान्तादिः सामापि तस्य वेदा बहवः प्रोक्ता हि वेदलोकेषु। वेदलुप्तेषु अस्य वेदादित्वात् सर्वमनूनां प्रयुज्यते अथादौ। वेदादि कथं न मामनीरयित्वा ब्राह्मणा ब्रह्म वदेयुः अब्रह्मदस्यात्। प्रणवः न मामनीरयित्वा ओंकारस्य प्रणव ओंकारम् अनुच्चार्य यदि ब्राह्मणा वेदाध्ययनं कुर्युः तत् अब्रह्म एव भवति, तद् वेद एव नावशिष्यते। अतएव सर्वादो वेदः। ओंकारं पूर्वमुच्चार्य व्याहरति तदनन्तरं त्रिपदामथोच्चार्य वेदाध्ययनमारभे। भवता वेदाध्ययनं कृतम्, भवि संहिता पठिता न हो? पूरा संपूर्णं पठितं। जी माध्यान्दिनी शाखा 10 अध्याय पर्यन्तं पठितम्। ओ न यस्य कस्यापि यदि प्रणवम् अनधीत्य अत्र स्मार्तपक्षे आदौ हरिः इति प्रयुज्यते। स्मार्ताः भवन्ति पञ्चदेवोपासकाः, तेषां पक्षे ओंकारं पूर्वं न उच्चार्यते, किन्तु हरिः हरिः ओम एवं वेदाध्ययनम् आरभ्यते। ऋग्वेदे अन्यत्र प्रोक्तं प्रणवस्य वेदादित्वास्य तु वेदादित्वात् सर्वमनूनां प्रयुज्यते अथादौ। अथादौ सर्वेषामेव मनूनां वैदिकानां लौकिकानामपि आदौ प्रणवः प्रयुज्यते। योनिश्च सर्वदेहे भवति स च ब्रह्म सर्वसंवादः। सर्वदेहे योनिः अर्थात कारणात्मना सर्वयोनये सर्वदेहाश्रयाय ब्रह्मणे सर्वसंवादाय संवादकाय इति नाम चतुष्टयम् अवगन्तव्यम्। न्यासमन्त्राणाम् आदावन्ते च प्रणवः प्रयुक्तः। तत्र न्यासमन्त्राणां यतोहि वे सर्वेपि भगवान् भाष्यकारः और भगवान विवरणाकारः विवरणाचार्यः ये कृष्णयजुर्वेदीयाः अभवन्। वतुरु अभो कृष्णयजुर्वेदीयाः आसन्। तत्र कृष्णयजुर्वेदीये मन्त्राणाम् आदौ अन्ते च प्रणवः प्रयुज्यते। सा च गायत्री प्रणवादिः प्रणवान्ता ब्राह्मणादि वर्णैः उपास्या प्राणायामादिभिः उपास्या सा द्विविधा शुद्धा अशुद्धाश्च। तत्र प्रणवान्ता इति गायत्री भाष्ये भगवता भाष्यकारेण गायत्री और भुङ्ग्या सर्वेपि वैदिका मन्त्राः येषाम् आदौ प्रणवः अन्ते च प्रणवः। किन्तु अत्र प्रणवः यो वेदादौ स्वरप्रोक्ता वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परसमहेश्वरः तद् वेदान्ते च प्रतिष्ठितः वेदस्य यत्र अवसानं तदनन्तरम् ओङ्कारः भवति। अतः सर्वेषामेव वेदानाम् उत्पत्तिः प्रणवात् अभवत्। प्रणवाद् ओङ्कारात्। ओङ्कारात् व्याहृतयः जायन्ते। भूर्वस्व इत्यादि
व्याहृतयः ओङ्कारात् प्रागुर्भवन्ति व्याहृतिभ्यः भूरादयः व्याहृतिभ्यः त्रिपदया विदत्रि। तो एवं क्रमेण भवति सृष्टि। अतएव और विलोमेन सर्वेपि वेदे प्रणवे अस्तमिताः अतएव वेदादिः वेदान्ते च इति शुक्लयजुर्वेदे तु पश्चात् न नियुज्यते। शुक्लयजुर्वेदे गायत्री प्रणवान्ता न भवति। तत्र अन्ते च प्रणवं कुर्वन् नासो वृत्तिमवाप्नुयात् इति केवलं माध्यन्दिनी शाकीयानां यद्वा वाजसनेयी शाकीयानामपि एवं नियमः वर्तते। किन्तु साधारणतया वेदादित्वात् सर्वमनूनां प्रयुज्यते आदौ। योनिश्च सर्वदेहे भवति स च ब्रह्म सर्वसंवादः। सर्वदेहे योनिः अर्थात् कारणं सर्वदेहाश्रयाय सर्वयोनये ब्रह्मरूपिणे संवादात्मने नमः। एवं अस्य नाम चतुष्टयम् अनेन सूच्यते। न्यासमन्त्राणाम् आदौ और अन्ते च प्रणवः प्रयुज्यते। योनिश्च सर्वऋक् च तदाद्यादिः अकारः भवति ऋग्वेदः, मध्ये भवति यजुर्वेदः और मकारः भवति सामवेदः। तस्य भेदा बहवः प्रोक्ता हि वेदलोकेषु। तो अस्य भेदाः प्रणवस्य वेदाः लोके वेदे च बहुभेदाः सन्ति। न्यासचैतु प्रोक्तं पूर्वोक्तं वेदादित्वम् उपादयति ऋक्चेति अग्निमीले ऋग्वेदादि। ऋग्वेदस्य प्रथमः अग्निमीले पुरोहितम् ओतारम् अग्निमीले पुरोहितम् ओतारं रत्नधातमं निहोता सत्सुवर्हिषे। प्रथमः किं वर्तते? अग्निमीले पुरोहितम् इत्यकारः। अनेन अकारः ऋग्वेदादि। समुद्रो बन्धुः इत्युकारः यजुरन्तरः। समुद्रो बन्धुः इति मन्त्रः यजुर्वेदस्य मध्ये वर्तते। मान्दादिः सामः मान्दादिः सामापि सामाः मकारान्तः। मकारः आदि अकारादिव सामवेद इत्यर्थः। अकारादिश्च ज्योतिरुत्तमम् इति साम समाप्तिः। तो आदिः अग्न आयाहि इति तस्यादिः अवशिष्टानि नामान्तराणि न्यासाय सूचयति। तस्य भेदः अवरक्षणे प्रणवः अवरक्षणे इति अवरक्षणगतिप्रीतिः त्रिपिति अवगमकान्ति प्रवेश श्रवण स्वास्थ्य सामर्थ्य स्वाम्य सामर्थ्य याचन क्रियेच्छा दीप्ति अवाप्य आलिंगन हिंसा दहन भावः वृद्धिष्वति धातु निष्पन्नानि वृद्धिषु धातु निष्पन्नानि लौकिक नामानि य उत्तरतः स ओंकार इत्यादि श्रुति सिद्धानि वैदिक नामानि इति विभागः। ओंकार अवरक्षणे इत्यस्मात् अवरक्षण इत्यस्य धातोः गति प्रीति रक्षण गति प्रीति तृप्ति अवगम कांति अव रक्षण गति प्रीति तृप्ति अवगम कांति प्रवेश श्रवण स्वामी असामर्थ्य याचन क्रिया इच्छा दीप्ति अवाप्ति आलिंगन हिंसा दहन भाव वृद्धि एवं भवति गति षड्विंशार्थः। श्रुतिसिद्धानि वैदिकनामानि इति विभागः। एवं षड्विंशप्रकाराः भवन्ति। प्रकृष्टेन प्रपूर्वकम् अवरक्षण धातु न ओंकारः अवधि यद्वा ओम तत्करोति इति ओम ब्रह्मणः वाच्यम् ओम तत्करोति इति ओंकारः। ओम तत्करोति इति ओंकारः। एवं उत्तरतः लौकिकानामपि और वैदिकानामपि श्रुतिसिद्धानि वैदिकानामि इति विभागः। अर्थात् अकारस्य प्रथमः ऋग्वेदस्य प्रथमः मन्त्रः, यजुर्वेदस्य मध्यमः मन्त्रः,
मकारस्य अन्तिमः मन्त्रम् आहत्य ओङ्कार इति ओङ्कारस्य मात्रात्रयाणां एतान् आहत्य भवन्ति ओङ्कारः। समुद्रो बन्धुरित्युकारो यजुरन्तरः समुद्रो बन्धुः अस्माद् उकारः। अग्निमीळ इत्यनेन हकारः, समुद्रो बन्धुः इत्यनेन उकारः, मान्तादिः सामापीति सामापि इत्यनेन साम मकारः, मान्तः मकारान्तः, आदिः अकारादिश्च सामवेद इत्यर्थः। यद्वा ज्योतिरुत्तमम् इति हि सामसमाप्तिः, सामवेदस्य अन्तिमो मन्त्रः। अग्निमीळे इति अकारः प्रथममन्त्रस्य अकारः और समुद्रो बन्धुरित्यस्य उकारस्य यजुषा मध्यमः मन्त्रः उकारः और मकारः ज्योतिरुत्तमम् इति मकारः सामवेदस्य अन्तिमो मन्त्रः। एतान् आहत्य अकार उकार मकार इति ओङ्कारस्य वैदिकी निष्पत्तिः वर्तते। और वैयाकरणदृष्ट्या अवरक्षणे इति धातोः अवधातोः रक्षणादि और वृद्धिपर्यन्तानां षड्विंश अर्थानां लौकिकनामानि भवन्ति। उत्तरतः स ओङ्कार इत्यादि श्रुतिसिद्धानि वैदिकनामानि इति विभागः। अत्र अयं न्यासक्रमः। अच्छा जी। उच्चार्योच्चार्य च तं क्रमान्नयेदुपरि षड्द्वयान्तान्तं मनसः स्मृते यदास्मिन् मनोलयं याति तावदप्यसेत। एनम् ओङ्कारे सर्वत्र वेदत्रयी सन्निविष्टा। उच्चार्य च तं क्रमान्नयेदुपरि षड्द्वयान्तान्तं षड्द्वयान्तान्तं द्वादशान्तम्। उच्चार्य प्रणवस्य उच्चारणं कुर्वाणः यद्वा अकार उकार मकार अस्य कला रूपेण अपि तान्त्रिकाणां मते पंचकला निवृत्ति प्रतिष्ठा और शांति विद्या शांति शांत्याति इति पंचकलानां पृथिव्यादि पंचमहाभूतेषु या भूतानां या कलाः भवन्ति तत्रापि पृथिव्याम् अकार उकार मकारः, अप्सु बिन्दुः, पुर्यष्टकाकारः, विद्या अर्थात् नादः और तदनन्तरं नादान्तः और तदनन्तरम् अन्यापि ये नादान्तकला इत्यादीनां शक्तिव्यापिनी इत्यादिषु इत्यादि आकाशे भवन्ति। एवं पंचकलारूपे तत् नृसिंहतापिनी उपनिषद दीपिकायां शंकरानंदेन भगवता एवं लिखितम्। उच्चार्य च तं क्रमान्नयेदुपरि तं प्रणवं क्रमाद् उपरि नयेत् षड्द्वयान्तं द्वादशान्तपर्यन्तम्। अकारश्च उकारश्च मकारश्च सपिन्दुकः नादः कला शक्ति अर्धमात्रा शांत तदनन्तरं शान्त्यातीत तत्र भवति नवकलात्मकः अकार उकार मकार अर्धेन्दु रोदिनी नाद नादांत नादांत शक्ति व्यापिनी सवना उन्मनी और द्वादशमी कला द्वादशं द्वादशान्तपर्यन्तम् एकैकस्य एकैक द्वादशान्ते तं प्रणवम् उपरि उपरि नयेत् मनसा स्मृते यदास्मिन् मनोलयं याति तावदप्यसेत। इं दीर्घं प्रणवम् उच्चार्यन् अकारम् आरभ्य द्वादशान्तपर्यन्तम् अकारस्य अन्तिमा या कला भवति कालाकालमकाल कल्पाकल्पविशेषज्ञं प्रणवं निर्मलं भजे इति द्वादशकलापर्यन्तं प्रणवम् उच्चार्य तदानीं मनः मनोलयं यान्ति। उन्मनी नाम यत्र मनः मनसातीत अन्तःकरण असम्भिन्नः यः बोधः तद्भवति उन्मनी अवस्था। तावदप्यसे दीर्घप्रणवस्य एवं विधानं अथवा द्वितीय प्रकार तत्तत् अधिकारिभेदेन अधिकार वैराग्यादि परिपाकतारतम्येन प्रणवस्य एकस्यैव प्रणवस्य बहुविधाः विकल्पाः सन्ति। प्रणवस्य अभ्यासः बहुविधाः भवति। अथवा बिन्दुं बिन्दुवर्तुलमावर्तैः त्रिभिरुपेतमेवमिव प्रोतं रविबिम्बेन समप्यसीत् सुधसुधामयं तेजः। बिन्दुं वर्तुलम् आवर्तैः त्रिभिः बिन्दुः त्रियावर्त एकावर्तं द्विरावर्तं त्रियावर्त एवं अनेन उपेतम् एवं
इव प्रोतं रविबिम्बेन सूर्यस्य बिम्बेन प्रोतम् अर्थात् तस्मिन् निखचितं समभ्यसेत स्नुतसुधामयं तेजः रविबिम्बे रविबिम्बे प्रणवस्य त्रिवर्तुलाकारं रूपं संस्मृत्य तस्मात् सुधामयं तेजः विनिस्सरति तस्मात् विनिर्गच्छति इति भावये। तेन किं भविष्यति? अपमृत्यु रोग पाप पाप्मा पाप्मजित् अचिरेण नृणां सिद्धितो योगः। तो अत्र यदि प्रथमे अधिकारः नास्ति केनचित् वैकल्येन वैदिके प्रणवे तर्हि आगमिकं वा पौराणिकं वा अप्यसे। ये जो श्लोकः अस्मिन् श्लोकः वर्तते किं नाम विष्णुं भासुत कपर्दा विष्णुं भासुत किरीटाङ्गदबलययुगा कल्पहारोदराङ्घ्रिं श्रोणीवक्षोषु भूषा मणिमुकुटमहाकुण्डला मण्डिताङ्गम्। ये पद्मपुराणस्य श्लोकः। पद्मपुराणे प्रणवस्य तस्य वाचकः प्रणवः प्रणवस्य एवं विधं मूर्तं ध्यानं प्रतिपादितं। यदि पौराणिकेऽपि प्रणवे वैदिके तु यदि अधिकारः नास्ति स्मार्तेऽपि प्रणवे यदि अधिकारः नास्ति तर्हि पौराणिकेऽपि प्रणवे अधिकारः नास्ति तर्हि आगमोक्तप्रणवम् अप्यसे। आगमोक्तप्रणवेऽपि यदि अधिकारः नास्ति अपमृत्यु रोग इत्यादिभिः बाधितः सन् तो सर्वादौ यस्य सतु यः यः केऽप्यापमृत्यु इत्यादिभिः रोगादिभिः अभिभूताः सो सर्वादौ तेषां निवृत्तिम् अपेक्षते, तेषां निवृत्तिम् इच्छति। साक्षात् परमानंदे और सर्वानर्तिनिवृत्ति परमानंद जो प्राप्ति रूप मोक्षे तस्य गतिः तस्य प्रवृत्तिः न संभाव्यते। अतएव तेषां कृते कामना सकामम् अपि प्रणवम् अभ्यसेत् इति लिखितम्। अस्मादग्रे प्रणवे नित्ययुक्तस्य यो यदिच्छति तस्य तत् प्रणवस्य अभ्यासेन सत्यसंकल्पत्वं विव्यञ्जसैव भवति। अतएव प्रणवे यः नित्ययुक्तः तस्य कृते काम्यकर्मसु अपि अपस्मार ददादीनां निवृत्त्यर्थं ये कदाचित् आयुष्कामाय यदि पुष्टिकर्मसु कूष्माण्डहोमादिषु प्रवृत्तः न स्यात् प्रणवेनैव प्रणवस्यैव ध्यान प्रकारान्तरेण प्रणवस्य उपासनया एव सर्वेपि प्रतिबन्धाः निवर्तन्ते। ततः अंतरायाणाम् अभावश्च इति पातञ्जलोक्ते अंतरायाणाम् अभावाय अपि प्रणवः एव अभ्यसेत। इतः अग्रे श्वः अस्य विचारः अध्ययनं भविष्यति। ओम स्फटिकरहित ओम नमोऽहं पदार्थाय लोकानां सिद्ध्येतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघन स्वात्म परमार्था भवत्। नारायण। नम्यन्ते स्वामित्रिणा।